गुरुवादिनामे च गुरु परमदैवतं गुरु परमदैवतं गुरु परशरणं नास्ति गुरु परशरणं नास्ति। तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। मन्नाथ श्री जगन्नाथ मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। नमस्तस्मै सदैकस्मै नमस्तस्मै सदैकस्मै कस्मै चिन्मसे नमः कस्मै चिन्मसे नमः। यदेतद्विश्वरूपेण यदेतद्विश्वरूपेण राजते गुरु राजते राजते गुरु राजते। नमो नमस्ते गुरवे महात्मने नमो नमस्ते गुरवे महात्मने। विमुक्त संगाय सदुत्तमाय विमुक्त संगाय सदुत्तमाय नित्यादयानंद रसा स्वरूपिणे नित्यादयानंद रसा स्वरूपिणे भुम्ने सदा पारदयाम्बुधाम्ने भुम्ने सदा पारदयाम्बुधाम्ने। यत् कटाक्ष शशिसान्द्रचन्द्रिका यत् कटाक्ष शशिसान्द्रचन्द्रिका पातधूत भवतापजश्रमः पातधूत भवतापजश्रमः प्राप्तवानयमखण्ड वैभव प्राप्तवानयमखण्ड वैभव मानन्दमात्मपदमक्षयं क्षणात् मानन्दमात्मपदमक्षयं क्षणात् मानन्दमात्मपदमक्षयं क्षणात् मानन्दमात्मपदमक्षयं क्षणात् मानन्दमात्मपदमक्षयं क्षणात् मानन्दमात्मपदमक्षयं क्षणात्। धन्योऽहं कृतकृत्योऽहं विमुक्तोऽहं भवाग्रहात् नित्यानन्दस्वरूपोऽहं पूर्णोऽहं तदनुग्रहात्। धन्योऽहं कृतकृत्योऽहं विमुक्तोऽहं भवग्रहात् नित्यानन्दस्वरूपोऽहं पूर्णोऽहं तदनुग्रहात्। कर्ताहम् अभोक्ताहम् अविकारहं क्रिया कर्ताहम् अभोक्ताहम् अविकारोऽहं क्रिया शुद्धबोधस्वरूपोऽहं केवलोऽहं सदाशिव शुद्धबोधस्वरूपोऽहं केवलोऽहं सदाशिव। असङ्गोऽहम् अनङ्गोऽहम् अलिङ्गोऽहम् अभङ्गुर असङ्गोऽहम् अनङ्गोऽहम् अलिङ्गोऽहम् अभङ्गुर प्रशान्तोऽहम् अनन्तोऽहम् अतान्तोऽहं चिरन्तनम् प्रशान्तोऽहम् अनन्तोऽहम् अतान्तोऽहं चिरन्तनम् प्रशान्तोऽहम् अनन्तोऽहम् अशान्तोऽहं चिरन्तनम् प्रशान्तोऽहम् अनन्तोऽहम् अशान्तोऽहं चिरन्तनम्। नारायणोऽहं नरकान्तकोऽहं नारायणोऽहं नरकान्तकोऽहं पुरान्तकोऽहं पुरुषोऽहमीश पुरान्तकोऽहं पुरुषोऽहमीश। अखण्डबोधोऽहमशेषसाक्षी अखण्डबोधोऽहमशेषसाक्षी निरीश्वरोऽहं निरहं च निर्मम निरीश्वरोऽहं निरहं च निर्मम। सर्वाधारं सर्ववस्तु प्रकाशं सर्वाधारं सर्ववस्तु प्रकाशं सर्वाकारं सर्वगं सर्वशून्यं सर्वाकारं सर्वगं सर्वशून्यं नित्यं शुद्धं निश्चलं निर्विकल्पं नित्यं शुद्धं निश्चलं निर्विकल्पं नित्यं शुद्धं निश्चलं निर्विकल्पं नित्यं शुद्धं निश्चलं निर्विकल्पं। ब्रह्माद्वैतं यत्यदेवाहमस्मि ब्रह्माद्वैतं यत्यदेवाहमस्मि। सर्वात्मकोऽहं सर्वोऽहं सर्वात्मकोऽहं सर्वोऽहं सर्वातीतोऽहमद्वय। सर्वातीतोऽहम् अद्वय। केवलखण्डबोधोऽहम्। केवलखण्डबोधोऽहम्। आनन्दोऽहं निरन्तर। आनन्दोऽहं निरन्तर। जले वापि स्थले वापि लोकस्थित जडात्मक। जले वापि स्थले वापि लोकस्थित जडात्मक। नाहं विलिप्यत धर्मैर्घट धर्मैर्न भोजता। छायास्पृष्टम् उष्णं वा शीतं वा सुष्ठु दुष्टु वा न स्पृशते वा यत्किञ्चित् पुरुषं तद्विलक्षणम्। न मे देहे न सम्बन्धो मेघेनैव विहायस। अतः कुतो मे तद्धर्म जाग्रत् स्वप्न सुषुप्तय। न साक्षिणं साक्ष्यधर्म संस्पृशति विलक्षणम्। अविकारमुदासीनं गृहधर्म प्रदीपवत्। मय्यखण्ड सुखाम्बोधौ पौधा विश्वविचय। उत्पद्यन्ते विलीयन्ते माया मारुतविभ्रमा। चलतु पादौ प्रतिबिम्बलोल्यं मौपाधिकमूढोधियो नयन्ति। सबिम्बभूतं रविवद् विनिष्क्रियं कर्तास्मि भोक्तास्मि हतोऽस्मि हेति। न मे प्रवृत्ति न च मे निवृत्ति सदैकरूपस्य निरंसकस्य। एकात्मको यो निविरो निरन्तरो वोमेव पूर्णं सकथं नु चेष्टते। वोमेव पूर्णं सकथं नु चेष्टते। पुण्यानि पापानि निरिन्द्रियस्य निश्चेतसो निर्विकृते निराकृते। कुतो ममाखण्ड सुखानुभूति भूते अनन्वगतमित्यपि श्रुतिः। गुरुदेव भगवान की जय। आरोपितं न प्रदोषकं भवेत् कदापि मूढैर्मतिदोषदूषितैः। नाद्रीकरतु सर्वभूमिभागं नाद्रीकरतु सर्वभूमिभागं मरीचिकावारि महाप्रवाह। कर्तापि वा कारयितापि नाहं भोक्तापि वा भोजयितापि नाहं द्रष्टापि वा दर्शयितापि नाहं सोऽहं स्वयं ज्योतिरनिदृगात्मा। अव्यक्तादिस्थूलपर्यन्तमेतत् विश्वं यत्राभासमात्रं प्रतीतं। व्योमप्रक्षं सूक्ष्मम् आद्यन्तहीनं ब्रह्माद्वैतं यत्यदेवाहमस्मि। यत्प्रत्यस्ताशेषमायाविशेषं प्रत्यग्रूपं प्रत्य आगम्यमानं सत्यज्ञानानन्त आनन्दरूपं ब्रह्माद्वैतं यत्यदेवाहमस्मि। आ गया भगत जी समझ में? आ गया। हाँ, और आ जाओ यहाँ। प्रकृति विकृति शून्यम। प्रकृति प्रकृति शून्यम। भावनातीत भावम। भावनातीत भावम। समरसम समानम। समरसम समानम। मान संबंध दूरम। मान संबंध दूरम। निगम वचन सिद्धं। निगम वचन सिद्धं। नित्यमस्मत् प्रसिद्धं। नित्यम।